अस्मच्छ्री गुरुचरणारविन्दाभ्यो नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणिकृतविधुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। अस्य अस्माकं चिन्तनविषयः बौद्धानां क्षणिकविज्ञानं किम्, तस्य निरसनं नैयायिकैः कथं क्रियते, किमर्थं क्रियते इति किञ्चित् चिन्तनीयमस्ति। तदेव इदानीं किञ्चित् पश्यामः। नन्वस्तु विज्ञानमेव आत्मा, तस्य स्वतः प्रकाशरूपत्वात् चेतनत्वं, ज्ञानसुखादिकं तु तस्यैव आकारविशेषः, तस्यापि भावत्वादेव क्षणिकत्वं। पूर्वं विज्ञानस्य उत्तरविज्ञाने हेतुत्वात् सुषुप्तावपि आलयविज्ञानधारा निराबाधा एव। मृगमदवासनावसितवसनैव पूर्वपूर्वविज्ञानजनितसंस्काराणाम् उत्तरोत्तरविज्ञाने सङ्क्रान्तत्वात् न अनुपपत्तिः स्मरणादेः इति चेत् एवं पर्यन्तं बौद्धानां मतम् अस्ति। इतः पूर्वं चार्वाकाणां मतम् आसीत्। ते वदन्ति यदि शरीरमेव आत्मा भवतु, इन्द्रियाण्येव आत्मा भवन्तु, तदा इन्द्रियाणाम् उपघाते कथं स्मृतिः इत्यादि नैयायिकानां वादे उक्तम् आसीत्। एवं मनः अपि न भवति आत्मा इत्यपि तत्र तेषां चार्वाकवादं निरस्तम् आसीत्। तदनन्तरं बौद्धाः एवं वदन्ति, भवतु वयमपि अङ्गीकुर्मः, चार्वाकमतं सम्यक् नास्ति इति, किन्तु अस्माकं मतं शृणोतु। ननु अस्तु विज्ञानमेव आत्मा, विज्ञानमेव आत्मा इति स्वीकरोतु। विज्ञानं किं? तस्य स्वतः प्रकाशरूपत्वात् चेतनत्वं। विज्ञानं स्वयं प्रकाशते, अतः तस्मिन् चेतनत्वं वर्तते विज्ञाने। ज्ञानसुखादिकं तु तस्यैव आकारविशेषः। ज्ञानं सुखं दुःखादिकं विज्ञानस्यैव आकारविशेषः भवति। तस्यापि भावत्वादेव क्षणिकत्वं। तद्विज्ञानमपि भावत्वं यत् सत् तत् यद्यपि वर्तते चेत् तत् क्षणिकमेव भवति। क्षणिकम् इत्युक्ते द्वितीय क्षणं वृत्ति ध्वंसप्रतियोगित्वं भवति। अत्र क्षणिकत्वम् अस्माकम् आकाशनिरूपणे यः क्षणिकत्वं विवक्षितः तत्तु तृतीयक्षणवृत्तिध्वंसप्रतियोगित्वम्, अत्र तु द्वितीयक्षणवृत्तिध्वंसप्रतियोगित्वं वर्तते। तदेव पूर्वविज्ञानस्य उत्तरविज्ञाने हेतुत्व। पूर्वविज्ञानं यद् वर्तते तत् उत्तर आगामिविज्ञानस्य हेतुः भवति, कारणं भवति। अतः सुषुप्तावपि, यदि सुषुप्तौ किं भवति इत्युक्ते सुषुप्तावपि आलयविज्ञानधारा इति वर्तते। तेषां विज्ञानद्वारा रूपद्वयम् अस्ति। प्रवृत्तिविज्ञानधारा आलयविज्ञानधारा इति। तदैव आलयविज्ञानद्वारा सुषुप्तावपि वर्तते। अतः मृगमदवासनवसितवसन इव। मृगमदम् इत्युक्ते कस्तूर्याः वासना, मृगमदस्य वासना, मृगमदवासना, तेन वासितं वसनं। यदा पटले मध्ये कस्तूरीं यदि वयं तत्र निवेशनं कुर्मः चेत् किं भवति? पटात् पटान्तरम् उपरि अपि अधः अपि मृगमदवासना तत्र सङ्क्रमणं भवति। तथैव पूर्वविज्ञानजनितसंस्काराणां संस्कारः कथम् उत्पद्यते तदा इति वयं पृच्छामः खलु नैयायिकाः। अत एव वदन्ति, पूर्वविज्ञानजनितसंस्काराणां पूर्वमेव यत् ज्ञानं जनितं तत्र संस्काराणाम् उत्तरविज्ञाने सङ्क्रान्तत्वात् सङ्क्रमणं भवति। अतः स्मरणादेः अनुपपत्तिः न भवति, स्मरणं तु भवति। यतः तदेव संस्कारम् अन्यत् संस्कारम् उत्पादयति खलु। संस्कारस्य सङ्क्रान्तत्वात् तत्र स्मरणस्य अनुपपत्तिः अपि नास्ति इति चेत् इति वदति।
बौद्धानां मतं किं भवति क्षणिकविज्ञानमेव आत्मा क्षणिकविज्ञानम् इत्युक्ते द्वितीयक्षणं विध्वंसं प्रतिवदितुं क्षणिकविज्ञानं प्रवृत्तिविज्ञानम् अथ च आलयविज्ञानम् इति वर्तते विज्ञानं स्वयं प्रकाशकं तद् अतः प्रकाशः वर्तते इति चेत् इति वर्तते इति कारणात् चेतनः अपि भवति विज्ञानस्य भावरूपत्वात् तदपि क्षणिकमेव भवेत् यत् सत् तत् क्षणिकम् इति तेषां मतः पूर्वविज्ञानम् उत्तरोत्तरविज्ञानस्य कारणं हेतुः इति उक्तं तैः यदि तदा चेत् यदा सुषुप्त्यावस्था वर्तते खलु तत्र तु तदा विज्ञानधारा नास्ति चेत् तदा तत्रस्थः ज्ञानं वा संस्कारं वा कथम् अग्रे गच्छति इत्युक्ते सुषुप्ति अवस्थायामपि आलयविज्ञानधाराया अविच्छिन्ना भवति अतः मृगमदवासनावसितवास एव पूर्वसंस्कारमपि उत्तरोत्तरसंस्कारम् उत्पादयति स्वानुभवजन्यसंस्कारम् उत्पादयति अतः स्मरणस्य अनुपपत्तिः इति दोषः न भवेत् अतः जगति यावन्तः पदार्थाः वर्तन्ते सर्वेपि विज्ञानस्वरूपाः एव अस्माकं मध्ये विज्ञानात् अन्यत् किञ्चिदपि नास्ति अस्मिन् जगति यत्र प्रमेयत्वं तत्र ज्ञानत्वम् इति प्रमेयत्वस्य व्यापकः एव अस्माकं ज्ञानत्वम् इति तेषां वादः ते अयं घटः अयं पटः इति बाह्यपदार्थानां ज्ञानं वयं वदामः खलु तत् तेषां मते प्रवृत्तिज्ञानं भवति तत् जाग्रत् स्वप्नावस्थासु वर्तते अहम् इति निर्विषयकज्ञानं वर्तते खलु तत् आलयधारायां वर्तते इति तेषां मतं यदा प्रवृत्तिज्ञानम् आलयज्ञानम् उभयज्ञानरूपविज्ञानमेव आत्मा इति तेषां मतम् नैयायिकाः किं वदन्ति इति चेत् बुद्धेः नामान्तरमेव यदि विज्ञानमिति भवान् वदति बुद्धिः इति जडरूपा भवति तर्हि चेतनत्वम् आत्मनि कथं वर्तते बुद्धिः यदि विज्ञानं स्यात् ज्ञानं यदि विज्ञानं स्यात् चेतनत्वम् आत्मनि कथं भवति न भवति अतः विज्ञानम् आत्मा ज्ञानाधिकरणं भवति ज्ञानं ज्ञानस्य अधिकरणम् अस्माकं मते न भवति गुणाधिकरणं गुणे एवम् अतः एवम् इति चेतेन यदि भवतां विज्ञानं वदन्तु तस्य जगद्विषयकत्वे सर्वज्ञत्व आपत्तिः यत्किञ्चित् विषयत्वं विनिगमनाभावात् यदि भवतां विज्ञानं क्षणिकम् इत्युक्ते तत् जगद्विषयकत्वं वा यत्किञ्चित् विषयकत्वं यदि जगद्विषयकत्वम् इत्युक्ते जगति यावन्ति वर्तन्ते तद् विज्ञानं सर्वमपि सर्वेषां भवेत् यदि शुनकः अपि ज्ञानवान् भवेत् मूषिकः अपि ज्ञानवान् भवेत् प्रतिमनुष्यः ज्ञानवान् सर्वज्ञः ज्ञानवान् न इत्युक्ते केवलं ज्ञानवान् सर्वज्ञः भवेत् सर्वेपि सर्वज्ञाः भवन्ति खलु तदा यदि जगद्विषयकत्वमेव विज्ञानम् इत्युक्ते सर्वेषां जगद्विषयकत्वं वर्तते तावदेव खलु सर्वज्ञत्व आपत्तिः न तथा नास्ति यत् किञ्चित् विषयत्वम् इति वदन्ति चेत् विनिगमनं किञ्चित् विषयत्वं किं भवति एकस्मिन् घटज्ञानं भवति एकस्मिन् पटज्ञानं भवति एकस्मिन् मठज्ञानं भवति एकस्मिन् अन्यज्ञानं भवति इति एकैकस्मिन् एकज्ञानं कस्य समीपे कः ज्ञानः वर्तते इति किं ज्ञानं वर्तते इत्यपि अस्माकं ज्ञातुं न शक्यते अतः विनिगमन अभावात् तत्र विनिगमनमेव नास्ति यदि सुषुप्तावपि विषयावभासप्रसङ्गात् यदि आलयधारा सुषुप्तावपि वर्तते चेत् नैयायिकाः किं वदामः न पुरीतन्नाड्यां प्रविशति अतः आत्ममनस्संयोगः तत्र न वर्तते अतः सुषुप्त्यावस्थायां तन्नास्ति इति किन्तु अत्र आलयधारा वर्तते इति कारणात् सुषुप्तावपि यदि विज्ञानधारा वर्तते चेत् तत्र विषयस्य अवभासं भवेत् खलु सुषुप्तावपि अवभासप्रसङ्गं तत्र भवेत् सर्वविषयाणाम् अवभासं भवेत् एवम् उक्ते तदानीं बौद्धः किं वदति निराकारा चित्सन्ततिः अनुवर्तते इति चेत् आकारमेव नास्ति तत् चित्सन्ततिः ज्ञानसन्ततिः तत्र वर्तते तदेव अनुवर्तते तत्र आकारं न भवति निष्प्रकारक निर्विषयकत्वमेव भवति आकारं विना एव चित्सन्ततिः सुषुप्तौ वर्तते चेत् नैयायिकाः वदति न
यदि तस्याः स्वप्रकाशत्वे प्रमाणाभावात् यदि चित्सन्ततिः इति वदामः ज्ञानम् इति वदन्ति ज्ञानम् इति अस्माकं मते तु ज्ञानं बुद्धिः एव भवेत् बुद्धेः नामान्तरमेव ज्ञानं यदि बुद्धेः नामान्तरमेव यदि विज्ञानं बुद्धिः तु जडरूपा भवति तदा चेतनत्वं कथं स्यात् आत्मनि बुद्धिः तु जडरूपा भवति अतः चेतनत्वं न भवेत् खलु आत्मा आत्मा ज्ञानाधिकरणं भवति ज्ञानं ज्ञानस्य अधिकरणं कदापि न भवति इति नैयायिकानां वादः तस्याः स्वप्रकाशत्वे प्रमाणाभावात् एवं बुद्धेः ज्ञानस्य विज्ञानस्य स्वप्रकाशत्वम् इति भवान् वदन्ति खलु तत्र प्रमाणं किञ्चिदपि नास्ति अन्यथा घटादीनामपि ज्ञानत्व आपत्तिः यदि प्रत्येकं विज्ञानं स्वप्रकाशकः चेतनवान् इत्युक्ते तदा प्रत्येकमपि ज्ञानमेव खलु घटमपि ज्ञानं पटमपि ज्ञानं मठमपि ज्ञानम् अन्यत् किञ्चिदपि ज्ञानं भवति पर्वतः अपि ज्ञानं वह्निरपि ज्ञानं सर्वमपि ज्ञानं भवति तदा स्वप्रकाशत्वं सर्वत्र वर्तते चेतनत्वं सर्वत्र वर्तते इति चेत् घटादीनामपि ज्ञानत्व आपत्तिः घटादीनामपि ज्ञानत्वं वर्तते खलु न च इष्टापत्तिः अस्माकं तु इष्टापत्तिः एव खलु तत्र इत्युक्ते विज्ञानव्यतिरिक्तवस्तुना अभावात् इति अस्माकं मते विज्ञानव्यतिरिक्तस्य अभावः एव वर्तते सर्वं बौद्धमते तु बाह्यपदार्थानां विज्ञानव्यतिरिक्तानां सत्ता एव न स्वीक्रियते अतः किं भवति घटपटादीनामपि विज्ञानमयत्वमेव स्वीक्रियते ज्ञानरूपत्वे न कश्चित् दोषः इति चेत् तदपि यदा ज्ञानस्य विषयः अन्यं फलं मन्यते इति अतः अतएव सर्वेषामेव पदार्थानां ज्ञानरूपत्वम् अनुपपन्नम् अस्तु तदा किं वदति नैयायिकः घटपटादेः अनुभूयमानस्य अपलपितुम् अशक्यत्वात् सर्वमपि विज्ञानमिति वदन्ति ज्ञानस्य इति अत एव तदा सति अस्तु चेत् विज्ञानादिपदार्थानां ज्ञानरूपत्वम् अस्तु तदा सति विज्ञानस्वरूपं घटपटादिभिः भिन्नम् अस्ति वा अभिन्नं किमयम् आकारः यदि विज्ञानान्तर्हि समायातं यदि घटपटादीनां यदि विज्ञानस्वरूपं भिन्नम् इति वदन्ति चेत् तत्सत् तत्र विज्ञानवादं तु निरस्तमेव यदि घटपटादीनां ज्ञानं भिन्नं भवति खलु तेषामपि एकमेव विज्ञानं वर्तते इत्येव खलु वर्तते अतः तद् भिन्नम् इति यदि वदन्ति चेत् विज्ञानवादं निरस्तं भवति अभिन्नम् इति वदन्ति तदा वदन्ति चेत् किं भवेत् नातिरिच्यते तर्हि समूहालम्बने यदि विज्ञानान्तर्हि भवेत् समायातं तु अन्यत् विज्ञानव्यतिरेकेण यदि अतिरिच्यते चेत् तदा भवति यदि नातिरिच्यते चेत् तर्हि किं भवति समूहालम्बने नीलाकारोऽपि पीताकारः स्यात् यदि समूहालम्बनात्मकं ज्ञानम् अस्ति इमे नीलपीते इति तत्र नीलपीतादिभ्रान्तिजनकम् इति नीलपीताद्याकाराणां समानविज्ञानमयत्वात् अतः स्वतन्त्ररूपेण कस्यचिदपि विषयस्य ग्रहणम् असम्भवं भवति नीलमेव स्वीकरणीयं यदि वा पीतमेव स्वीकरणीयं द्वयोः अपि एकमेव ज्ञानं तत्र भासते यदि नीलत्वपीतत्वादीनाम् अपोहरूपेण ग्रहणम् इति वदामः अपोहं तु तत् भिन्नभिन्नत्वं यदि भिन्नभिन्नत्वरूपेण अपोहरूपम् इति अस्माकं मते वर्तते अपोहरूपः नीलत्वादिविज्ञानधर्म्यम् इति चेत् तदपि न स्वीकर्तुं शक्यते यतः यत् अपोहरूपधर्मः तदपि विज्ञानरूपत्वात् मिथ्याभूतः एव भवति नीलत्वादीनां विरुद्धानां एकस्मिन् असमवेशात् इति तथा च नीलत्वपीतत्वादीनां परस्पर समानाधिकरणानां परस्पर असमानाधिकरणं नीलत्वपीतत्वस्य समानाधिकरणं नास्ति असमानाधिकरणानां विज्ञानरूपिणी एकस्मिन् धर्मे स्थितिः कदापि न वर्तते समावेशः कदापि न वर्तते यदा उदाहरणार्थं वयं वदामः चेत् उष्णत्वशीतत्वरूप विरुद्धधर्माः सन्ति चेत् तदा एकस्मिन् धर्मिणे स्थितिः तत्र वर्तनीयम् असम्भवः भवति तदैव अत्र विरुद्धानां धर्माणाम् एकस्मिन् असमवेशात् इतरधा विरोध अवधारणस्यैव दुरुपपक्षत्वात् इति अतः
उष्णत्वशीतत्वरूपविरुद्धधर्माः वर्तन्ते चेत् एकस्मिन् धर्मणे तत्र असम्भवमेव भवति दुरुपपक्षत्वात् विरोध अवधारणमेव तत्र स्वीकर्तुं न शक्यते न वा वासनासङ्क्रमः भवति वासनासङ्क्रमः इति उच्यते खलु तदपि वयं न स्वीकुर्मः यतः वासना इति गुणः इति स्वीकुर्मः चेत् गुणे गुणः न वर्तते गुणे क्रिया न वर्तते सङ्क्रमः तत्र न सम्भवति यदि वासनासङ्क्रमः प्रसङ्गं भवता अङ्गीकृतं चेत् माता पूर्वज्ञानं भवति पुत्रः उत्तरज्ञानं भवति मातुः यद्यत् संस्कारं वर्तते पूर्वज्ञानं वर्तते तद् पुत्रस्यापि न भवेत् अतः मातृपुत्र्योरपि वासनसङ्क्रमप्रसङ्गात् इति तदा न च उपादेयभावः नियामकः इति वाच्यं यदि उपादानकारणानां वासनासङ्क्रमः एव युक्तम् इत्युक्ते माता तु पुत्रं प्रति निमित्तकारणमेव इति उच्यते तदपि न युक्तं यतः पूर्वपूर्वविज्ञानानाम् उत्तरोत्तरविज्ञानं प्रति सङ्क्रमणस्य असम्भवात् एवं सङ्क्रमणं भवितुं न अर्हति यतः विज्ञानं तदा सङ्क्रमणं न भवति ज्ञानं यतः सर्वं क्षणिकमिति बौद्धसिद्धान्तविरोधाच्च सर्वमेव क्षणिकं स्यात् खलु तदा तत्र यदि द्वितीयक्षणे एव तद् नश्यति तत्र संस्कार उत्पत्त्यर्थं समीहानाय एव वर्तते तदपि न युक्तं पूर्वपूर्वविज्ञानानाम् उत्तरोत्तरविज्ञानं प्रति सङ्क्रमम् एवं भवति इति वक्तुमेव तस्य सङ्क्रमणस्यापि तत्र समयाभावः असम्भवात् अतः सर्वं क्षणिकमिति तेषां मतः गुणेषु गुणमपि न वर्तते क्रिया अपि न वर्तते इति नियमात् वासना नाम्ने गुणे सङ्क्रमरूपक्रियायाः अभावः एव तत्र वर्तते वासनायाः सङ्क्रम असम्भवात् उत्तरस्मिन् उत्पत्तिरेव सङ्क्रमः तदा नेयं सङ्क्रमः उत्पत्तिरेव इत्युक्ते उत्तरस्मिन् उत्पत्ति उत्तरविज्ञाने यद् उत्पद्यते तदेव सङ्क्रमः इत्युच्यते चेत् तदपि न उत्पादकाभावात् उत्पादकपूर्वविज्ञानस्य प्रथममेव नश्यति खलु उत्पादकपूर्वविज्ञानं तन्नाशानन्तरं संस्कारस्य आनन्त्यप्रसङ्गात् तदा यदा नश्यति चेत् संस्कारं कथम् उत्पद्यते यदि उत्तरज्ञानस्यैव उत्पादकत्वे उत्तरज्ञानमेव उत्पादयति इत्युक्ते तदा पूर्वज्ञानस्य उत्तरज्ञानेन कः सम्बन्धः वर्तते अतः उत्तरविज्ञाने कथम् उत्पद्यते उत्पादकत्वं लभ्यते कथम् उत्पद्यते तस्य प्रागभावः वर्तते वा न वा तदा कथम् उत्पद्यते एतद् अनन्तं तदा आनन्त्यप्रसङ्गः स्यात् संस्कार आनन्त्यप्रसङ्गः यदा पूर्वविज्ञानस्य प्रथममेव नाशः सम्भवात् संस्कार आनन्त्यप्रसङ्गं भवति एवं बौद्धमतं क्षणिकविज्ञाने अतिशयविशेषः कल्प्यते इति चेत् न बौद्धमते ते किं वदन्ति तत्र अतिशयः इति वयं स्वीकुर्मः एकः कल्पना वर्तते अस्माकं समीपे अतिशयविशेषः इति तत् वयं स्वीकुर्मः इत्युक्ते नैयायिकवति मानाभावात् तत्र प्रमाणं नास्ति किञ्चिदपि नास्ति कल्पना गौरवाच्च केवलं कल्पनायाः गौरवमेव भवेत् तत्र सर्वमपि पुनः प्रागभावकल्पना पुनः तत्र उत्पत्तिकल्पना तरः एतत् सर्वमपि कल्पनीयं भवति गौरवमपि भवति एतेन क्षणिकशरीरेष्वेव चैतन्यमपि प्रयुक्तं क्षणिकशरीरेष्वेव चैतन्यमपि बौद्धमतानां भवति गौरवात् अतिशये मानाभावाच्च यदि बीजादावपि सहकारी समवदान असमोदानाभ्यामेव उपपत्तेः कुर्वद्रूपत्व कल्पनाच्च बीजादावपि सहकारी समवदान असमोदानाभ्यामेव उपपत्तेः कुर्वद्रूपत्व कल्पनात् इत्युक्तं तदा कुसूलस्थबीजे तु अंकुरोत्पत्तिः न भवति क्षेत्रस्य यदि बीजं यदा अंकुरोत्पत्तिः भवति अतः कुर्वद्रूपत्वम् इति फलोत्पादनं कल्पनात् फलोत्पादनं तत्र तेन तद्धर्मः वर्तते यस्मिन् बीजे कुर्वद्रूपत्वधर्मः वर्तते तदेव अंकुरम् उत्पादयति अन्यद् न उत्पादयति इति तेषाम् अभिप्रायः सहकारी समवदान असमवदानाभ्यां सहकारी कारणं तत्र अस्ति चेदेव तदा सहकारी समवधानात् अंकुरस्य उत्पत्तिः इति कल्पना तेषां मते वर्तते।
किन्तु नैयायिकानां तत्तु स्वीकार्यं नास्ति। क्षणिकविज्ञानम् आत्मा इति सः निरसनं करोति। यतः तत्र प्रमाणमपि नास्ति। एवं ज्ञानम् इत्युक्ते ज्ञानं जडः भवति, तस्मिन् बुद्धेः अन्यत् नामान्तरमेव भवति। अतः तस्मिन् आत्मकल्पना सम्यक् न युज्यते इति नैयायिकानां वादः वर्तते। धन्यवादाः, नमस्काराः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। श्रीगुरुभ्यो नमो नमः।